सहस्राक्षं शतधारमूषिभिः पावनं कृतं तेन सहस्रधारेण पवमानः पुनातु माम् येन पूतमन्तरिक्षं यस्मिन् वा पुरुषि श्रित तेन सहस्रधारेण पवमानः पुनातु माम् येन पूते द्यावा पृथिवी आपः पूता अथो स्वः तेन सहस्रधारेण पवमानः पुनातु माम् येन पूते अहोरात्रे दिशः पूता उत येन प्रदिशः तेन सहस्रधारेण पवमानः पुनातु माम् येन पूतौ सूर्या चन्द्रमसौ नक्षत्राणि भूतकृतः सह येन पूतः तेन सहस्रधारेण पवमानः पुनातु माम् येन पूता वेदिर